बिभर्ति स्वाराज्यं वृषशिखरि शृङ्गारि करुणे सुनासीरो देवासुरसमरनासीर सुभटः दये दुग्धो धन्वत्ययुगसुधा सिन्धुनयतः स्वदाश्लेषान् नित्यं जनितमृतसञ्जीवनदशाः स्वदन्ते दान्तेभ्यः श्रुतिवदन कर्पूरगुलिकाः विशुन्वन्तश्चित्तं वृषशिखरि विश्वम्भरगुणाः जगज्जन्मस्तेम प्रलयरचना केलिरसिकः विमुक्त्येकद्वारं विघटितकवाटं प्रणयिनाम् इति त्वय्या यत्तं द्वितयमुपधीकृत्य करुणे विशुद्धानां वाचां वृषशिखरिनाथ स्तुतिपदम् परिक्षोभोन्मीलच्छितिकलुषकूलङ्कषजरैः अनुच्छेदैरेतैरवटतटवैषम्यरहितैः प्रवाहैस्ते पद्मासहचर परिष्कारिणि कृपे विकल्प्यन्ते नल्पा वृषशिखरिणो निर्जरगुणाः किलं चेतो वृत्ते किमिदमिति विस्मेर भुवनं कृपे सिंहक्ष्माभिकृतमुखचमत्कारकरणं भरन्यासच्छन्न प्रबलभृतिन प्रावृतभृतां प्रतिप्रस्थानं ते श्रुतिनकरशृङ्गाटकजुषः त्रिविधसिदचित्सत्तास्तेम प्रवृत्तिनियामिका वृषगिरिविभोरिच्छा सा त्वं परैरपराहता कृपणभरभृत् किङ्कुर्वाण प्रभूतगुणान्तरा वहसि करुणे वैचक्षण्यं मदीक्षण साहसे वृषगिरिपते हृद्या विश्वावतार सहायिनी क्षपितनिखिलावद्या देवी क्षमादिनिषेविता भुवन जननी पुंसां भोगापवर्गविदायिनी वितमसि पदे व्यक्तिं नित्यां विवर्षिदये स्वयमुदयिन सिद्धाद्या विष्कृताश्च शुभालयाः त्रिविध विभवव्यूहा वासाः परं च पदं विभोः वृषगिरिमुखे श्वेते स्विच्छावधि प्रतिलब्धये दृढविनिहिता निश्रे निस्त्वं दये निजपर्वभिः हितमिति जगद्दृष्ट्या क्लृप्तैरक्लृप्तफलान्तरैः अमतिविहितैरन्ये धर्मायितैश्च यदृच्छया परिणत बहुच्छद्मा पद्मा सहाय दये स्वयं प्रदिशसि निजाभिप्रेतं नः प्रशाम्यदपत्रपा अतिविधिशिवैरैश्वर्यात्मानुभूतिरसे जनान् अहृदयमिहोपच्छन्द्यैषामसङ्गदशार्पिणीं दुषितजनता तीर्थस्नानक्रमक्षपितैनसां वितरसि दये वीतातङ्का वृषाद्रिपते पदम् वृषगिरिसुधा सिन्धौ जन्तुर्दये निहितस्त्वया भवभयपरीतापच्चित्ते भजन्नगमर्शनम् मुषितकलुषो मुक्तेरग्रेसरैरभिपूर्यते स्वयमुपनतैः स्वात्मानन्दप्रभृत्यनुबन्धिभिः अनितरजुषामन्तर्मूले अप्यपाय परिप्लवे कृतविदनका विच्छिद्यैषां कृतेयमवश्यताम् प्रपदनफलप्रत्यादेशप्रसङ्गविवर्जितम् प्रतिविधिमुपादत्ते सार्धं वृषाद्रिहितैषिणाम् क्षणविलयिनां शास्त्रार्थानां फलाय निवेशिते सुरपितृगणे निर्वेशात् प्रागभिप्रलयं गते अधिगत वृषक्ष्मा बृह्णातामकालवशं वदां प्रतिभुवमिह व्याचक्युस्त्वां कृपे निरुपप्लवां तदुपसदनादद्यश्वो वा महाप्रलयेऽपि वा वितरति निजं पादाम्भोजं वृषाचलशेखरः तदिह करुणे तत्तत्क्रीडा तरङ्गपरम्परा सरतमतया दृष्टायास्ते दुरत्ययतां विदुः प्रणिहितधियां त्वत्सं वृग्ने वृषादृशिखामणौ ससृमरसुधाधाराकारा प्रसीदति भावना दृढमिति दये दत्तास्वादं विमुक्तिबलाहकम् विवृतगरुतो निध्यायन्ति स्थिराशय शासकाः कृपे विगतवेलया कृतसमग्रपोषै त्वया कलिज्वलन दुर्गते जगति कालमेघायितम् वृषक्षितिधरादिषु स्थितिपदेषु सानुप्लवैः वृषाद्रिपतिविग्रहैर्व्यपगता किलावग्रहैः प्रसूय विविधं जगत्तदभिवृद्धये त्वं दये समीक्षणविचिन्तन प्रभृतिभिः स्वयं तादृशैः विचित्रगुणचित्रितां विविधदोषवैदेशिकीं वृषाचलपते स्तनुं विशसि मत्स्यकूर्मादिकां युगान्तसमयोचितं भजति योगनिद्रारसन् वृषक्षितिवृधीश्वरे विहरणक्रमाज्जागृति उदीर्ण चतुरर्नवी कदनवेदिनी मेदिनीं समुद्रतवती दये तदभिचुष्टया संश्रया तटापटलभीषणे सरभसाट्टहासोद्भटे स्फुरत्कृतिपरिस्फुटदृक्टिकेऽपि वक्त्रे कृते दये वृषगिरीशितुर्धनुजडिम्भदत्तस्तना सरोजसदृशा दृशा समुदिता कृतिर्दृश्यते प्रसक्तमधुनाभिः प्रणिहितैः सपर्योदकैः समस्तदुरितच्छिदा निगमगन्धिना त्वं दये अशेषमविशेषतत्सृजगन्धनाद्रीशितुः चराचरमसीकरश्चरणपङ्कजेनाङ्कितम् परश्वसतपोधनप्रधनसत्क्रतूपाकृत क्षितीश्वरपशुक्षरक्षरजकुङ्कुमस्ताटकैः वृषाचलदयालुना ननु विहर्तुमालिप्यताः
निधाय हृदये दये निहत रक्षितानां हितं कृपे कृतजगद्दिते कृपणजन्तु चिन्तामणे रमा सहचरं तदा रघुधुरीनयन्त्याद्वया व्यपद्यत सरित्पतिस्तकृतवेक्षणात् तत्क्षणात् प्रकृष्टबहुपादः प्रशमहेतुना सेतुना कृपे पर्वतः त्वया वृषगिरीषु दुःक्रीडितं जगद्दितमशेषतस्तदितमित्तमर्ताप्यते मदच्चलपरिच्युतप्रणतदुष्कृतप्रेक्षितैः हतप्रबलदानवैर्हलतरस्य हेलाशतैः प्रभूतविबुधद्विषद्भरणखिन्न विश्वम्बरा वराभनेन स्थलात्वमवतार्य लक्ष्मीधरं निराकृतवती दये निगमसौधदीपश्रिया विपश्चितदिगीतया जगति गीतयान्तं तमः वृषाद्रिहयता दिनप्रबलधूर्मरुत्प्रेङ्कितः दिशास्फुटतविर्गुणस्वदवसेकसंस्कारवान् करिष्यति दये कलिप्रबलकर्म निर्मूलनः पुनः कृतयुगाङ्कुरं भुवि कृपाणधाराधरः विश्वोपकारमिति नाम तदादुहानाम् अद्यापि देवि भवतीमवधीरयन्तं नाथे निवेशय वृषाद्रिपतेर्दये त्वं न्यस्तस्वरक्षणफलं त्वयिमां त्वयैव नैसर्गिकेन सरसा करुणे नियुक्ता निम्नेतरेऽपि मयि देवि दतिर्यदि स्यात् विस्माभये कृशगिरीश्वरमप्यवार्य वेलादिलङ्घनदशेव महाम्बुराशेः विज्ञातशासनगतिर्विपरीतवृत्त्या वृत्रादिभिः परिचितां पदवीं भजामि एवं विधे वृषगिरीशदये मयि त्वं दीने विभो शमयदण्डधरस्वलीलां माताः सोक्तिघनकञ्चुकवञ्चितान्यः पश्यत्सु तेषु विदधाम्यति साहसानि पद्मा सहाय करुणेन ऋणस्ति किं त्वं घोरं पुलिङ्गशकुनेरिव चेष्टितं मे विक्षेपमर्हसि दये विबलायितेऽपि व्याजं विभाव्य वृषशैलपतेर्विहारं स्वाधीनसत्त्वसरण्य स्वयमत्र जन्तोः द्रागीयसी दृढतरा गुणबाहुरा त्वं सन्तन्यमानमपराधघनं विचिन्त्य त्रस्यामि हन्त भवतीं च विभावयामि अन्नाय मे वृषगिरीशदये जहीमाम् आशीविषग्रहणकेलिनिभामवस्थाम् औत्सुक्यपूर्वमुपहृत्य महापराधान् मातः प्रसादयितुमिच्छति मे मनस्वाम् आलिष्यता निरवशेषमलब्धतृप्तिः साम्यस्य हो वृषगिरीशधृतादये त्वं दह्यादृशाचलपतिप्रतिगेऽपि न त्वां घर्मोपतप्त इव शीतलदामुदन्वान् सा मामरुन्धुतभरण्यसनानुवृत्तिः तद्वीक्षणे स्पृशदये तव केलिपद्मैः दृष्टेऽपि दुर्बलधियं दमनेऽपि दृष्टं स्नात्वापि धूलिरसिकं वदनेऽपि भीमं बद्ध्वा गृहाण वृषशैलपतेर्दये मां तद्वारणं स्वयमनुग्रह शृङ्खलाभिः नातः परं किमपि मे त्वयि नाथनीयं मातर्दये मयि कुरुष्व तथा प्रसादं बद्धादरो वृषगिरिप्रणयी यथासौ मुक्तानुभूतिमिह दास्यति मे मुकुन्दः निस्सीमवैभवदुषां विशतां गुणानां स्तोतुर्दये वृषगिरीश गुणेश्वरीं त्वां तैरेव नूनमवशैरभिनन्दितं मे सत्यापितं तव बलादकुतोदयत्वम् अद्यापि तद्वृषगिरीशदये भवत्या आरम्भमात्रमनिदं प्रथमस्तु कीनां सन्दर्शितस्वपरनिर्वहणासहेताः मन्दस्य साहसमिदं त्वयि नो मे प्रायोदये त्वदनुभावमहाम्बुराशौ प्राचेतसः प्रभृतयोऽपि परं दरस्थाः तद्रावतीर्णमदलस्पृशमाप्लुतं मां पद्मापते प्रहरनोचितमाद्रियेताः वेदान्तदेशिकपदे विनिवेश्य बालं देवोदयाशतकमेतदवादयन्मां वैहारिकेण विधिना समये गृहीतं वीणाविशेषमिव वेङ्कटशैलनाथः अनवधिमधिकृत्य श्रीनिवासानुकम्पाम् अविगतविषयत्वात् विश्वमव्रीडयन्ति विविधकुशलनीवी वेङ्कटेशप्रसूता सुतिर्यमनवद्या शोभते सत्त्वभाषा शतकमिदमुदारं सम्यगभ्यस्यमानान् वृषगिरिमधिरुध्य व्यक्तमालोकयन्ति अनितरशरणानामादिराज्ये विषिञ्चेत् शमितैमदपक्षा शार्गधन्वानुकम्पा विश्वानुग्रहमातरं यदिषजत्स्वर्गापवर्गां सुधा सद्रीचीमिति वेङ्कटेश्वर कविर्भक्त्यादयामस्तु च पद्यानामिह यद्वितेय भगवत्सङ्कल्पकल्पद्रुमात् झञ्झामारुतदूतसूतनयतस्साम्पादिकोऽयं क्रमः विश्वानुग्रहमातरं यदिषजत्स्वर्गापवर्गां सुधा सद्रीचीमिति वेङ्कटेश्वर कविर्भक्त्यादयामस्तु च पद्यानामिह यद्वितेय भगवत्सङ्कल्पकल्पद्रुमात्
झञ्झामारुतदूतसूतनयतः साम्पादिकोऽयं क्रमः कामं सन्तुमितः करं विदगुणावद्यानि पद्यानि नः कस्यास्मिन् शतके शतम्बुकतके दोषश्रुतिं शाम्यति निष्प्रत्यूह वृषाद्रिनिर्जरजरत्कारस्थलेनोच्चलन् दीनालम्बन दिव्यदम्पतिदया कल्लोलकोलाहलः कामं सन्तुमितः करं विदगुणावद्यानि पद्यानि नः कस्यास्मिन् शतके शतम्बुकतके दोषश्रुतिं शाम्यति निष्प्रत्यूह वृषाद्रिनिर्जरजरत्कारस्थलेनोच्चलन् दीनालम्बन दिव्यदम्पतिदया कल्लोलकोलाहलः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः वादित्वशिरोभङ्ग पञ्चानन पराक्रमः श्रीमान् वेङ्कटनाथार्य विजयताम्बुवि श्रीमते निगमान्त महादेशिकाय नमः श्रीमते भगवते भाष्यकाराय महादेशिकाय नमः।